समयः पञ्च अधिक पञ्चवादनम् पञ्चाधिक पञ्चवादनम् पञ्चाधिक पञ्चवादनम् पञ्चाधिक षड्वादनम् पञ्चाधिक षड्वादनम् पञ्चाधिक नववादनम् पञ्चाधिक नववादनम् पञ्चाधिक अष्टवादनम् पञ्चाधिक एकादशवादनम् पञ्चाधिक पञ्चवादनम् पञ्च अधिक पञ्चाधिक पञ्चवादनम् इदानीं कः समयः दशाधिक पञ्चवादनम् उत्तमम् दश अधिक दशाधिक पञ्चवादनम् दशाधिक अष्टवादनम् दशाधिक अष्टवादनम् दशाधिक नववादनम् कः समयः दशाधिक नववादनम् उत्तमम् कः समयः दश ऊन पञ्चवादनम् दशोन पञ्चवादनम् कः समयः दश ऊन दशोन पञ्चवादनम् उत्तमम् कः समयः दशोन षड्वादनम् कः समयः दशोन षड्वादनम् कः समयः दशोन सप्तवादनम् दशोन सप्तवादनम् दशोन एकादशवादनम् दशोन एकादशवादनम् दशोन नववादनम् दशोन नववादनम् दशोन पञ्चवादनम् उत्तमम् कः समयः कः समयः उत्तमम् पञ्चोन पञ्चवादनम् पञ्च ऊन पञ्चोन पञ्चवादनम् पञ्चोन षड्वादनम् उत्तमम् कः समयः पञ्चोन अष्टवादनम् उत्तमम् कः समयः उत्तमम् पञ्चोन सप्तवादनम् उत्तमम् कः समयः पञ्चोन नववादनम् पञ्चोन नववादनम् उत्तमम् कः समयः पञ्च ऊन पञ्चोन एकादशवादनम् पञ्चोन एकादशवादनम् उत्तमम् पञ्चोन उत्तमम् दशवादनम् पञ्चोन दशवादनम् उत्तमम् पञ्चोन द्वादशवादनम् पञ्चोन द्वादशवादनम् पञ्चोन पञ्चवादनम् उत्तमम् सम्यक्